नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं श्रीराम नाम वरानने। सच्चिदानन्दाय नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत। श्रीसीतारामाभ्यां नमः। अत्र अद्य अहं सोमवासरे निर्धारित समयानुसारे भवतां पुरतः अहम् उपस्थितोऽस्मि। यतोहि अद्य अस्मिन् समूहे संस्कृतशौर्यमिति नामके अन्तर्जाले भूषणसारग्रन्थं तत्रापि धात्वर्थप्रकरणं व्याख्यातुं सङ्कल्पः अस्माभिः कृतः आसीत्। तस्यैव कृतस्यास्य संकल्प विशेषस्य संपूर्त्यर्थम् अद्य अहं समुपस्थितोऽस्मि। तत्र ये सन्नद्धाः सन्ति, ये मां पश्यन्ति, ये इदानीं नैव आगताः सन्ति, तेषां सर्वेषां श्रोतॄणां कृते अस्ति इयं सूचना यद् यथाशीघ्रम् अस्मिन् अन्तर्जाले अस्मिन् समूहे संबद्धाः सन्नद्धाश्च श्रीमन्तः भवेयुः। यतोहि अयं कालः भूषणसार पठनपाठनस्य अध्यापनस्य वा अयं कालः भवतां पुरतः समागतो विद्यते। अतः अत्र येन केनापि रूपेण सम्बद्धाः सन्नद्धाश्च सन्ति अस्माकं शुभचिन्तकाः छात्राः एवञ्च संस्कृतशास्त्रेषु समर्पितजीवनाः आचार्याः सदाचारिणः विद्वांसः तपस्विनः अन्ये च ये सन्ति तेषां सर्वेषाम् अहं संस्कृतशौर्यमिति पक्षतः स्वागतं व्याहरामि। गतसप्ताहे भूषणसारग्रन्थः मया अध्यापितः आसीत्। अस्मिन्नपि सप्ताहे दिनत्रयं यावत् सग्रन्थः अध्यापयिष्यते इति निश्चयः कृतः। अतः ये मां नावलोकयन्ति यद् अयं कालः अद्य निश्चितः तेऽपि इदानीं सूचयेयुः यत् यथाशीघ्रम् अत्र आगच्छन्तु। अहं सर्वप्रथमं भगवन्तं विश्वनाथं वारं वारं प्रणम्य गुरुचरणानां कृपाप्रसादं हृदि निधाय अद्य पुनः वैयाकरणभूषणसारग्रन्थं व्याख्यातुम् अत्र उपस्थितोऽस्मि, प्रस्तुतोऽस्मि। अहं भवतां पौनः पुण्येन स्वागतम् अहं व्याहरामि। ये अस्माकं छात्राः सन्ति यत्र कुत्रापि तेऽपि यत्र यथाशीघ्रं सन्नद्धाः स्युः इति अहम् अभ्यर्थये। अस्य संस्कृतशौर्य इति अन्तर्जालस्य संयोजकः अत्यन्तमस्माकं प्रियः श्रीराजकुमारः वर्तते। तेभ्यः धन्यवादं प्रयच्छामि
यत् एतादृशं विशिष्टतमं कार्यं सः इदानीं सञ्चालयति। महान् आनन्दस्य अयं कालः सञ्जातः। किमर्थं यत् अध्ययन अध्यापनम् अस्माभिः प्रतिदिनम् अनुष्ठीयते। तत्र गत सप्ताहे फलव्यापारयोर्धातुः आश्रयेतु तिङ्स्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति कारिकाम् अवलम्ब्य विशिष्टं व्याख्यानं मया तत्र गत सप्ताहे विहितम्। तत्र फलस्य लक्षणं किमस्ति एतस्मिन् विषये चर्चा मया कृता आसीत्। किन्नाम एतद् ग्रन्थाभिप्रेतं फलम्। फलपदं बहुत्र शब्दशास्त्रे प्रयुक्तं विद्यते। स्वरितितः कर्तृभिप्राये क्रियाफले तत्रापि फलम् अस्ति। तत्रत्यं फलं फलव्यापारयोः अत्रत्यं फलं किम् ऐक्यम् आहोषित अनयोः फलयोः परस्परं किमपि वैषम्यम् एतस्मिन् विषये मया तत्र चर्चा कृता आसीत्। यत् एतद् ग्रन्थे फलव्यापारयोर्धातुः या कारिका विद्यते दीक्षितस्य तस्यां कारिकायां घटकतया प्रविष्टं यत् फलं तत्फलं सर्वथा पारिभाषिकम् अस्ति। पारिभाषिकस्य फलस्यास्य निरूपणं कृत्वा इदानीं पारिभाषिकव्यापारस्माभिः निरूप्यते इति मे दृढीयान् संकल्पः, भवतां दृढीयान् विश्वासः। अतः विश्वासभावनैव विश्वासं कुर्वता श्रीमता अनुदिनम् अनुगम्यते इति महान् आनन्दः अस्माकं सर्वेषां कृते। अत्र जितेन्द्र द्विवेदी, योगेशचन्द्र भुवालः, नैनेयः एवं भूताः अनेके छात्राः, विद्वांसः, शुभचिन्तकाः सन्नद्धाः ते अवगच्छन्त्येव कथं भूतः अयं ग्रन्थः। विचारसरणिः कीदृशी वर्तते, विचारपरम्परायाम् अयं ग्रन्थः कथं भूतः विद्यते इति श्रुत्वा भवन्तः आनन्दम् अनुभवन्ति। श्रावं स्मारं च आनन्दम् अनुभवन्ति भवन्तः, ग्रन्थलाभं प्राप्नुवन्ति भवन्तः। यत्र कुत्रापि निवासं कुर्वन्तः भवन्तः सन्ति, येन केनापि स्थाने भवन्तः तिष्ठन्तः सन्ति, यस्यां कस्यां परिस्थितावपि भवन्तः तिष्ठन्तः सन्ति, ते सर्वेपि भवन्तः आञ्जस्येन ग्रन्थरहस्यं प्राप्तुं शक्नुवन्ति इति महान् आनन्दस्य विषयः। अनूप द्विवेदी अपि इदानीम् आगतः, राधा बिलेण्डेर्मान् अपि मच्छिष्यापि श्रोतुं कामनया अत्र कक्षायाम् आगता। तेषां तासां च अहं स्वागतं व्याहरामि। यथा भगवान् श्रीकृष्णः समागतानां सर्वासां गोपिकानां विषये स्वागत संभाषणं कृतवान्। तत्र रासपञ्चाध्याय्याम् अस्ति एकं पद्यं, केवलं प्रसङ्गवशात् मया उच्यते। स्वागतं वो महाभागाः प्रियं किंकरवाणि महा ब्रजस्यानामयं कच्चित् ब्रूहि तदागमन कारणम्। भगवान् श्रीकृष्णः वदति, श्रीकृष्णः उवाच स्वागतं वो महाभागाः। वह महाभागाः स्वागतं वर्तते, युष्माकं सर्वासां गोपिकानां स्वागतं अस्ति। किम अहं प्रियं करवाणि। अत्र अनेकाः गोपिकाः आगताः सन्ति। तदा भगवान् श्रीकृष्णः कथयति, प्रियं कार्यं कीदृशम् अवशिष्टं यत् कर्तुम् अहम् इदानीम् आत्मानं संकल्पयामि। तादृशं प्रियं कार्यं किमस्ति ब्रूहि। किन्तु काप्यपि गोपी तत्र तस्मिन् काले नोवाच, नोक्तवती किमपि यत् मदीयं प्रियं किमस्ति, जीवानां प्रियं किमस्ति इति न कोपि न वा कापि जानाति। किन्तु भगवान् श्रीकृष्णः बारंबारं समुद्घोषयति यत् प्रियं किं करवाणि, अहं प्रियं किं करवाणि।
यतो हि प्रियः अस्ति कश्चित् प्रिय पदार्थः किमपि वस्तु तत्त्वं प्रियम् इति ज्ञातुं सर्वथा दुस्सकम्, अतएव तस्मिन् काले मौनम् अवलम्बते सा गोपीति। अतः पुनः प्रक्षति भगवान्, ब्रजस्य अनामयं वर्तते न वा, ब्रजस्य अनामयं ब्रूहि तदागमन कारणम्, आगमनस्य कारणं किम् इति ब्रूहि। अतः भवन्तः अत्र सन्नद्धाः अनेकेषु क्षेत्रेषु निवासं कुर्वाणाः नैके विद्वांसः अत्र अन्तर्जाले अस्मिन् समूहे भूषणसार ग्रन्थं श्रोतुं तत्कामनया च भवन्तः अत्र सन्नद्धाः। अतः इदानीं यत् प्रियतमं भवदीयं कार्यं तत् सम्पादयितुम् अहम् आत्मानं संकल्पयामि। तत्र गत सप्ताहे केवलं प्रसंगस्य संस्मरणं यथा स्यात् तदर्थम् अत्यन्तम् अल्पीयसा कालेन प्रसंगम् उपस्थापयामि। गत सप्ताहे फल विषयिणी चर्चा मया कृता आसीत्। कथं शब्दशास्त्रे फलस्य बहुविधानि लक्षणानि कृतानि सन्ति, फलस्य अनेकविधं स्वरूपं तत्तत् आचार्यैः प्रतिपादितम्। कश्चिद् आचार्यः वदति अन्येच्छा नधीनेच्छा विषयत्वं फलत्वं, कश्चिद् वदति तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ प्रकारता निरूपित विशेषता शालित्वं विशेषतावत्वं वा फलत्वं, कश्चिद् वदति यम उद्दिश्य क्रियायां प्रवृत्ति ही तत्फलम्। एवं रीत्या फलपदस्य प्रयोगः शब्दशास्त्रे अनेकेषु स्थलेषु प्रयोगः विद्यते। तस्य स्वरूपमपि अनेकविधं तत्र प्रकरणानुसारं प्रसंगानुसारं शाब्दिकैः परिभाषितं परिष्कृतं। किन्तु भूषणसारस्थं फलं किमस्तीति तद् तस्मिन् विषये शाब्दिकाः नागेशोत्तर शाब्दिकाः सम्प्रति येषां शाब्दिकानाम् अध्ययनम् अस्माभिः क्रियते ते प्रतिपादयन्ति परिष्कुर्वन्ति फलं तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वं जन्यत्वं आरोपिता अनारोपित उभय साधारणं ग्राह्यम्। जन्यत्वं प्रयोज्यत्वे तदुभय साधारणं ग्राह्यम्। अतएव सत्तानुकूल व्यापारे सत्तायां जन्यत्वाभावेपि परिपाल्यत्व रूपस्य प्रयोज्यत्वस्य क्षैमिकी प्रयोज्यतायाः सत्त्वेपि तत्र न क्षतिः। एतत् सर्वं यथा परं अधीतम् अभ्यसितं तद्मया पूर्वस्मिन् सप्ताहे प्रतिपादितमासीत्। सम्प्रति प्रतिज्ञातं किमस्ति यद् अस्मिन् सप्ताहे वक्तव्यम्। अस्मिन् सप्ताहे दिनत्रयं यावत् पाठयिष्यामि इति प्रथमः संकल्पः। तत्र किं पाठयिष्यामि? व्यापारस्य स्वरूपं। यतो हि फलव्यापारयोर्धातुः अस्यां कारिकायाम् आदौ फलमागतं, श्रुतक्रमानुरोधेन फलस्य आदौ लक्षणं विहितं, तदनन्तरं किं श्रुतं किं श्रूयते? व्यापारः। अतः व्यापारस्य स्वरूपमत्र किमस्ति? व्यापारपदेन किं गृह्यते? सर्वत्रापि व्यापारः इति व्यवहारः अस्माभिः क्रियते। यदि वैयाकरणाः व्यापारस्वरूपं वक्तुं नैव शक्नुवन्ति तदा अन्यः दार्शनिकः न कोऽपि तत्स्वरूपम् उपस्थापयितुं शक्नोति। अतः अवश्यं मीमांसकमतं कटाक्षयन् किमप्यपूर्वं स्वरूपं तस्य व्यापारस्य अस्माभिः उपस्थापनीयं, येन व्याकरणस्य प्रभावः सर्वेष्वपि क्षेत्रेषु न केवलं प्रक्रियाग्रन्थेषु दर्शनेष्वपि अस्माकं महान् प्रभावः परिवर्ति एतत् सर्वं प्रतिपादयति ग्रन्थकारः। अतः अद्य प्रस्तावितं वर्तते
प्रस्ताविकम इदमस्ति यद व्यापारस्य स्वरूपम परिभाषणीयम एवंच फलस्य व्यापारस्य परिभाषणानन्तरं तत्र किं किं प्रमाणं वर्तते तत्र दोषः कः अस्ति अन्येषां दार्शनिकानाम् आक्षेपः कथं भूतः एतत् सर्वम् अस्मिन् सप्ताहे विचार पथि विचार मार्गे सर्वं तावत् संकल्पितं विद्यते यथाक्रमम् उपस्थापयिष्यामीति दृढीयान् संकल्पः। तत्र कौण्डभट्टः फलव्यापारयोर्धातुः आश्रयेतु तिङ्स्मृता फलस्य निरूपणानन्तरं व्यापार विषये किं वक्ति व्यापारस्य स्वरूपं प्रतिपादयितुं किमिच्छति तदा कौण्डभट्टः कथयति व्यापारस्तु भावना विधा व्यापारस्तु भावना विधा साध्यत्वेन अविधीयमाना क्रिया तत्र किं स्वरूपं यथा कश्चित् जिज्ञासुः आगतः पृच्छति नृप इत्यस्य कोऽर्थः तदास्माभिः लिख्यते नृपः मध्ये रेखाद्वयं तदनन्तरं राजा इति भूपतिः तदा पृच्छति अत्रापि काठिन्यमनुभूयते तदा नृपतिः रेखाद्वयं मध्ये भूपतिः अत्रापि काठिन्यं तदा लिखति राजा इति तदवदेव ग्रन्थस्य शैली यत्रापि अस्ति। व्यापारः कः इति कश्चित् जिज्ञासुः आगतः पृच्छति कः व्यापारः भवद्भिः व्यापारः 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 इति सर्वत्र कोलाहलः क्रियते किन्तु व्यापारस्य स्वरूपं कीदृशं वर्तते तदा स्वयमेव रेखाद्वयं मध्ये दत्त्वा रेखाद्वयं मध्ये कृत्वा लिखति ग्रन्थकारः भावना विधा इति किन्तु अत्रापि काठिन्यम् अनुभूयते व्यापारो नाम कः तदा रेखाद्वयं कृत्वा भावना विधा तत्रापि काठिन्यम् अनुभूय पुनः रेखाद्वयं कृत्वा साधित्वेन विधीयमाना क्रिया इति विवरणं व्यापारस्य एतानि विवरणानि सन्ति किन्तु एतैः विवरणैः किं व्यापारस्य स्वरूपं सर्वैः श्रीमद्भिः शाब्दिकैः आत्मानं शाब्दिकं मन्यैः किं सर्वम् अवगतं विवरणेन तदा विचारयन्तु। विचारयन्तु भवन्तः अनेके नैके अध्यापकाः मम पार्श्वे बहुकालम् अध्ययनं कर्तुं कदाचित् समागताः आसन् एवं भूताः अत्र सन्नद्धाः सन्ति महता प्रयासेन अहं पाठयामास्तान् तत्र किं सर्वम् अनुभूतं व्यापारः रेखाद्वयं कृत्वा भावना विधा पुनः रेखाद्वयं कृत्वा साध्यत्वेन विधीयमाना क्रिया अनेन विवरणेन यथा नृपतिः भूपतिः तदनन्तरं राजा इति अनेक विवरणैः नृपति पदार्थः अवगम्यते किन्तु अत्र अनेक विवरणैः किं व्यापार पदार्थः अवगम्यते अधिगम्यते नो चेत् तदा विवरणम् अत्यन्तं क्लेशकरं कष्टप्रदं वर्तते किन्तु विवरणानां विवरणम् अस्माभिः करणीयं यतोहि गुरुपरम्परायां गुरुप्रसादं गृहीत्वा भवतां पुरतः अहम् उपस्थितोऽस्मि अतएव सर्वं विवरणस्यापि विवरणं कर्तुमहं पारयामि कारणं तत्र गुरुचरणानां प्रसादः अनेके गुरवः काश्यां विशेषतः येषां सन्निधौ सर्वाण्यपि परिष्कारशास्त्राणि मया अनुभूतानि न भवन्ति तादृशः कश्चित् केचन विद्वांसः यादृशः पुरुषार्थः तैः विहितः
अतएव कास्यामपि तेषाम् इदानीमपि सर्वेषु विद्युत्सु मुखे तेषां नाम अग्रे आगच्छति। ते भवन्ति अस्माकं गुरवः प्रातस्मरणीयाः वन्दनीयाः पंडितप्रवराः पंडितल्लजाः श्री मिश्रमहाभागाः भवन्तु। परिषदि अनेके भवन्तु, किन्तु नास्ति तादृशः अनुभवः न वा सदाचारः। तं विना केवलं संतोषाय संकल्पयन्तु आत्मानम् अहं पंडितोऽस्मि, पांडित्यं तु व्यपगतं वर्तते इति सदाचारवन्तः। अतः मिश्रचरणानां प्रसादेन विवरणानां विवरणम् अस्माभिः क्रियते। अत्र व्यापारस्तु भावना विधा इति एकं व्यापारस्य विवरणम्। भावना विधा, भावना इति कथं लिख्यते? मीमांसक मतं कटाक्षयितुं, मीमांसक मतं निराकर्तुं भावना पद प्रयोगं करोति ग्रंथकारः। मीमांसक मतं किमस्ति? मीमांसकैः भावनायाः आख्यातार्थत्वम् आख्यातवाच्यत्वं मीमांसकैः अंगीक्रियते, तन्न असमभ्यं रोचते। अतएव ग्रंथकारः आदौ एव लिखति व्यापारः भावना विधा, व्यापारः धातुवाच्यः, तदा भावना इति शब्देन अभिधीयमाना या भावना, व्यापार शब्देन व्यवह्रियमाना या भावना, अभिधीयमाना या भावना, सा भावना एव व्यापारः। सच भावना धातुवाच्या, भावनाया धातुवाच्यत्वं, यतो हि फलव्यापारयोर् धातु आदौ निरूपणात्। अतः भावनायाः आख्यातवाच्यत्वं येषां मीमांसकानां मतमासीत् तन्मतं कटाक्षेन आह व्यापारस्तु भावना विधा इति। तत्र व्यापारस्तु भावना विधा, भावना अभिधा इति, अभिदधाति इति अभिधा। अभिदधाति, किम अभिदधाति? फलं जनयति। या भावना फलं जनयति सा अभिधा। आतश्चोपसर्गेति सूत्रेण कर्तरि अंग प्रत्ययः, आतश्चोपसर्गेति सूत्रेण अंग प्रत्ययः। आहोश्चित आतश्चोपसर्गेति सूत्रेण कर्तरि का प्रत्ययः। साध्यत्वेन अभिधीयते या सा अभिधा इति तेनैव सूत्रेण तादृशेन अन्येन सूत्रेण कर्मणि अंग प्रत्ययः। अतः साध्यत्वेन अभिधीयते या सा अभिधा इति एका व्युत्पत्तिः, अभिदधाति या सा अभिधा इति द्वितीया व्युत्पत्तिः। प्रथमायां व्युत्पत्तौ कर्तरि का प्रत्ययः, द्वितीयायां व्युत्पत्तौ कर्मणि अंग प्रत्ययः इति भावना अभिधा इत्यर्थः। भावना इति व्यापारस्य अपरं नाम, अपरम अभिधानम, अपरम कथनम, अपर व्यवहारः। एवं भावना व्यापारयोः ऐक्यं, भावना व्यापारयोः साम्यं, भावना व्यापारयोः समानार्थकत्वं केवलं नाम आन पूर्व्यां भेदः। यथा अन्यत्रापि पर्याय स्थले केवलम अक्षराणां भेदः, वाच्ये नास्ति कश्चन भेदः, तदवदेवत्रापि भावना पदेन भावना रूपेण व्यवह्रियते व्यवहारः यस्याः एवं भूता भावना नामिका या क्रिया शयेव व्यापारः। किम अनेन व्यापारस्य स्वरूपमागतम्? व्यापारस्तु भावना विधा, अभिदधाति जनयति फलम् इति अभिधा, कर्मणि का प्रत्ययः, एवं साध्यत्वेन
अभिधीयते यासा विधा साध्यत्वेन विधीयमान व्यापारः एव भावना एवं व्युत्पत्त्या किम व्यापारस्य वास्तविकं स्वरूपम् आगतम् नैव आगतम् नैव संतोषं वयम् अनुभवामः। तदानीं यदि संतोषस्य अनुभवः न भवति तदा द्वितीयं लक्षणं करोति ग्रन्थकारः। यदि एकेन लक्षणेन संतोषः न जातः शाब्दिकानां तदा लक्षणान्तरं करोति ग्रन्थकारः। लक्षणान्तरं करोति तच्च लक्षणं साध्यत्वेन अभिधीयमाना साध्यत्वेन अभिधीयमाना इति लक्षणान्तरं। साध्यत्वेन अभिधीयमाना क्रिया व्यापारः कस्तावद् व्यापारः व्यापारस्य किं स्वरूपं तदा ग्रन्थकारः वक्ति साध्यत्वेन अभिधीयमाना क्रिया एव व्यापारः व्यापारस्य इदं स्वरूपम्। अत्र साध्यत्वेन इति तृतीया आगता। अत्र तृतीया विभक्तिः। यथा पर्वतो वह्निमान् धूमात् इत्यादौ वह्निः वह्नित्वेन साध्यम् धूमः धूमत्वेन हेतुः पर्वतः पर्वतत्वेन पक्षः तदा वह्नित्वेन साध्यं साध्यो वह्निः धूमत्वेन हेतुः धूमः तर्हि धूमत्वेन साध्यत्वेन इत्यत्र तृतीया आगच्छति वह्नित्वेन आगच्छति तृतीया विशेषणे आगच्छति साध्यत्वेन विशेषणे तृतीया तृतीयायाः विशेषणं प्रकारः अर्थः प्रकारत्वं तृतीयार्थः प्रकृत्यादिभ्यः उपसंख्यानमिति वार्तिकेन तृतीया सा तृतीया उपपद विभक्तिः तस्यार्थः संबन्धः। अतः प्रकारत्वरूपः संसर्गः तृतीयार्थः तस्य प्रकारत्वस्य विभक्त्यर्थस्य कुत्र अन्वयः अभिधानी अभिधीयमाना इति एतद् घटक अभिधान क्रियायां तर्हि साध्यत्व प्रकारकं यद् अभिधानं तत्रापि अभिधीयमान इत्यत्र सानच प्रत्ययः कर्मणि कर्म प्रत्यार्थः विषयत्वं तस्मात् साध्यत्व प्रकारक अभिधान विषयत्वं यत् क्रियात्वं स एव व्यापारः साध्यत्व प्रकारक कम यद अभिधानम तद विषयता निरूपकम यद अस्तिति तस्यैव ग्रहणं व्यापार पदेन एवंच साध्यत्व प्रकारक अभिधान विषयत्वं व्यापारत्वं क्रियात्वं साध्यत्व प्रकारक प्रतीति विषयत्वं वा यतो हि प्रतीति अभिधानं नाम प्रतीति अभिपूर्वक अभिधीयमाना इत्यत्र अभिधीयमान इत्यत्र कर्मणि प्रत्ययः तत्र प्रकृत्यर्थः प्रतीतिः तर्हि सविषयक धातूनां समभिव्याहारे कर्म प्रत्यार्थ विषयता अतएव अभिधीयमानत्वं नाम प्रतीति विषयत्वं तस्यां प्रकृत्यर्थ प्रतीतौ साध्यत्वेन इति तृतीयान्तार्थस्य प्रकारत्व संसर्गेण अन्वयः तथा च साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वमेव व्यापारत्वम् इति व्यापारस्य लक्षणम्। मन्येहं भवद्भिः सर्वैः सम्यक्तया अवगतम्। साध्यत्व प्रकारक प्रतीति विषयत्वं साध्यत्व प्रकारक प्रतीति विषयत्वं व्यापारत्वं साध्यत्व प्रकारक प्रतीति विषयीभूता या क्रिया स एव व्यापारः। किन्तु यदि साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वम् इति व्यापारस्य लक्षणं क्रियते तदा घटं करोति इत्यादौ घटं करोति इत्यादौ घटे अतिप्रसंगः घटेपि साध्यत्व प्रकारक प्रतीति विषयता अस्ति। अयं घटः दण्डेन साध्यः उत्पाद्यः अतः साध्यत्व प्रकारक प्रतीति विषयत्वं घटे अस्ति अतः व्यापार लक्षणं द्रव्ये गतं तस्मात् अतिव्याप्तिः कथं ग्रंथकारेण कौण्डभट्टेन श्रीमता शाब्दिकेन अनेन कथम उक्तं साध्यत्वेन विधीयमाना क्रिया व्यापारः
इदम लक्षणम समीचीनम न प्रतिभाति घटं करोति इत्यादौ घटेपि सत्वात् अति प्रसंगः। अतः एतादृशस्य अति प्रसंगस्य निराकरणाय किं करणीयम् अस्माभिः इति चिन्तायां ग्रंथकारः अग्रे लिखति यत् पदांतर समभिव्याहारा प्रयोज्य एतन्निवेश्यम् पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं यत् क्रियात्वं स एव व्यापारः। पदांतर समभिव्याहारा प्रयोज्य घटं करोति इत्यत्र घटे साध्यत्व प्रकारक प्रतीतिः क्रिय धातु प्रयोज्या वर्तते। यदि करोति इति क्रियायाः उपादानं तत्र न स्यात् तदा घटे साध्यत्व प्रकारक प्रतीति विषयता नैव स्यात्। यतः करोति पदस्य उपादानम् अस्ति अतएव साध्यत्व प्रकारक प्रतीति विषयत्वं घटे। अतः नेदं लक्षणम् इदमस्ति पदांतर समभिव्याहारा प्रयोज्य। अत्र साध्यत्वं पदांतर समभिव्याहार प्रयोज्यं वर्तते। करोति इत्याकारक यत् पदं वर्तते घट पदातिरिक्तं पदं यत् करोति पदं तत् समभिव्याहार प्रयोज्यम् एव घटे साध्यत्वम्। अतः पदांतर समभिव्याहार प्रयोज्य साध्यत्व प्रकारक प्रतीतिः अत्र वर्तते न अप्रयोज्य। पचति इत्यादौ अत्र पदांतरस्य आवश्यकता नास्ति। अतः पदांतर समभिव्याहार अप्रयोज्यं साध्यत्वं तत्प्रकारक प्रतीति विषयत्व रूपं क्रियात्व विशिष्ट यः व्यापारः तस्य ज्ञानम् इदानीं संभवति। अतः इदं लक्षणं संपन्नं सर्वथा निष्कृष्टम इदं लक्षणं सर्वथा सिद्धांतभूतम इदं लक्षणं यत् पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक अभिधान विषयत्वं क्रियात्वम् एव व्यापारः एतादृशं लक्षणम् इदानीं सुसंपन्नम्। तथा च पदांतर समभिव्याहार मंत्रेणापि तत्र साध्यत्वेन प्रतीतिः तस्मात् तादृश प्रतीति विशिष्टं यत् क्रियात्वं तदवच्छिन्नः यः अधः संतापनादि व्यापारः तादृश व्यापारवाचकत्वं धातौ तस्मात् धातुवाच्यत्वमपि व्यापाराणां सुतरां सिद्धम्। तत्र इदानीं साध्यत्व प्रकारक पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वं यत् क्रियायाः व्यापारस्य लक्षणम् अत्र आगतं तत्र इदानीं सोत्प्रेक्षितत्वं निरस्यति। सोत्प्रेक्षितत्वम् इदं लक्षणं मत् उत्प्रेक्षितं मयैव कल्पितम् आहोषित किमपि प्रामाणिकं वर्तते इति। सोत्प्रेक्षितत्वं निराकर्तुम् अग्रे गच्छति ग्रंथकारः। स्वयं उत्प्रेक्षितम् इदं लक्षणं चेत् तदा न ग्राह्यम्। यदि आचार्य परंपरातः गुरु परंपरातः इदं लक्षणम् अधिगतं चेत् तदा ग्राह्यम्। तदा कौण्डभट्टः कथयति पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वं यल्लक्षणम् अस्माभिः विहितं तल्लक्षणं सर्वथा सोत्प्रेक्षितं नास्ति अपितु तत्रापि शिष्ट पुरुषाणाम् आचार्याणां व्यवहारो विद्यते। तस्मात् इदमपि लक्षणं प्रामाणिकं लक्षणं वर्तते। आचार्यैः इदं लक्षणम् अभिहितम्। केन आचार्येण उक्तं तदा कथयति भर्तृहरिणा। भगवान् भर्तृहरिः पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं व्यापारत्वम् एतादृशं लक्षणमपि भगवान् भर्तृहरिः करोति प्रमाणयति लक्षणम् अमुम्। किं कथयति भर्तृहरिः तदा कौण्डभट्टः कथयति उक्तं च वाक्यपदीये तस्मिन् सन्दर्भे उक्तं वर्तते। किमस्ति वाक्यपदीये उक्तं जेन इदं पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वमिदा एतावत् लक्षणम् इदानीं सर्वथा प्रामाणिकम् आगतम्।
तत् विषये किमुक्तं भर्तृहरिणा तदा ग्रंथकारः कथयति भर्तृहरिः इदानीं ब्रूते यावत् सिद्धमसिद्धं वा यावत् सिद्धमसिद्धं वा साध्यत्वेन विधीयते आश्रितक्रमरूपत्वात् सा क्रिया इत्यभिधीयते। साध्यत्वेन विधीयते यथा मया उक्तं व्यापारस्तु भावना विधा साध्यत्वेन विधीयमाना क्रिया तादृशम् एव भर्तृहरिरपि ब्रूते। भर्तृहरिः अपि कथयति साध्यत्वेन विधीयते यावत् सिद्धमसिद्धं साध्यत्वेन विधीयते तत्सर्वं क्रिया इति व्यपदिश्यते। तर्हि यावत् शब्दस्य अर्थः सर्वं। यावत् इत्यस्य विवरणं वर्तते सर्वं। यावत् सर्वं सर्वं यावत् सर्वम् इति पदेन किं ग्राह्यम्? सिद्धम् असिद्धम्। यावत् शब्दस्य विवरणं गुरुचरणैः पंडितप्रवरैः मिश्रमहाभागैः जेषां कीर्तिः न केवलं काश्यां विश्वस्मिन् इदानीमपि दोधूयमाना वर्तते। जेषां पताका अद्यापि गगने चुम्बति। एवं भूताः पंडितमचर्चिकाः विशिष्ट पांडित्य व्याकरण शास्त्रीय पांडित्यम आदधाना अस्माकं गुरुचरणाः पंडित प्रवरा राम मनोहर मिश्र महाभागा तैरपि कदाचित् अध्यापनावसरे उक्तमासीत् यावत् इत्यस्य अस्ति विवरणं सर्वम्। मया तत्र कस्मिंश्चित् काले दृष्टं। तदा दर्पणकारः महान् पंडितः अहमदाबाद नगरे वर्षं यावत् अहं गतवान्। समग्रं दर्पणं तत्र अध्यापितं केवलं गुरुप्रसादात् मिश्रचरणप्रसादात् सर्वम् अध्यापितं। केचन सन्ति अस्माकं परम्परायां जे इदानीं कथयितुं लज्जां कुर्वन्ति यत् ते अस्माकं गुरवः यतो हि स्वार्थसिद्धिर्न भविष्यति। किन्तु नहि, ईश्वरः पश्यति। यदि अस्ति अस्माकं पार्श्वे तादृशः विश्वासः तादृशं तपः तादृशम् आचरणं तर्हि कस्यचित् जीवस्य आवश्यकता एव नास्ति। केवलं गुरुप्रसादात् सर्वं प्राप्तुं शक्यते अस्माभिः। दृढीयान् विश्वासः आवश्यकः। किन्तु केचन सन्ति जे इदानीमपि इतः पूर्वं पठनाय आगताः मम पार्श्वे ते कथयन्ति स्म कथयन्ति च अहं रहसि पठितुम् इच्छामि। अन्यथा सर्वे अवगम ज्ञास्यन्ति यत् तेषां गृहे अयं पठितुं गच्छति ज्ञास्यन्ति। मया उक्तं दूरतः एव भवान् पलायनं करोतु। एतादृशस्य परंपरा विच्छेदकस्य जनस्य अध्यापनं मत् नाहं कर्तुं शक्नोमि। अतः भगवत्पाद शंकराचार्येणापि परंपरा विच्छेदस्य कृते बहु उक्तम्। अतः अत्र यावत् शब्दस्य विवरणं गुरुचरणैः कृतं सर्वं। सर्वम् इत्यस्यापि को अर्थः? यदि यावत् इत्यस्य विवरणं सर्वं तर्हि सर्वं पदेन किं ग्राह्यं? तदा आगच्छति सिद्धं, तदनन्तरम् आगच्छति असिद्धं। क्रिया द्वयी वर्तते। क्रिया द्वयी क्रिया स्थिति। समग्रेपि जीवने केवलं द्वयी क्रिया एव अस्माभिः प्राप्यते। संपूर्णं जीवनं यापयामः, संपूर्णे जीवने भ्रमामः, किन्तु क्रिया द्वयी एव प्राप्यते। एका सिद्धा एका च असिद्धा। सिद्धा क्रिया का अस्ति? सिद्धा क्रिया अपाक्षित भूतकालावच्छिन्नाया क्रिया सा क्रिया सिद्धा वर्तते। तस्याः नाम अपाक्षित। अपाक्षित पदव्यवहार पदेन समागता प्रतीयमाना या क्रिया सा सिद्धा। असिद्धा क्रिया पक्ष्यति
पक्ष्यति पचति एवं व्यवधानम् आगच्छति। व्याख्याने इंटरनेट संबंधी बारंबारम अयं यंत्रः मां सूचयति भवतां डेटा इदानीं संपूर्णं जातम् इति सूचयति। अतः यथाशीघ्रं समापयिष्यामि। सिद्धम् अपाक्षीत् असिद्धं पचति पक्ष्यति सर्वमपि व्यापारपदेन बोध्यं। तस्माद् व्यापारस्य अद्य लक्षणं मया विहितं। पदांतर समभिव्याहारा प्रयोज्य साध्यत्व प्रकारक प्रतीति विषयत्वं क्रियात्वमेव व्यापारः। एतादृश लक्षणं तर्हि सिद्धम असिद्धम साध्यत्वेन अभिधीयते, सा क्रिया व्यपदिश्यते। एकः हेतुः आगतः क्रिया व्यपदेशे आश्रित क्रम रूपत्वात्। इयं क्रिया साध्यत्वेन अभिधीयमाना सिद्धा सिद्धा वा क्रिया आश्रित क्रम रूपा वर्तते। यतः आश्रित क्रम रूपा अतः क्रिया इति। आश्रितं क्रम रूपम यस्याः आश्रितं क्रम रूपम यया। तर्हि आश्रितं क्रम रूपम यस्याः क्रियायाः सा क्रिया आश्रित क्रम रूपा, तस्याः भावः आश्रित क्रम रूपत्वं, तस्मात् आश्रित क्रम रूपत्वात्। आश्रितः आश्रितं क्रम रूपम पूर्वापरीभूत अवयवसः अवयव युक्ता क्रिया। क्रियायां पौर्वापर्यं वर्तते इति। आदौ इयं क्रिया तदनन्तरम् इयं तदनन्तरं यथा पचादिषु व्यापारेषु क्रमरूपता अस्ति। क्रमेण सर्वेपि व्यापाराः उत्पद्यमानाः उत्पत्स्यमानाश्च सन्ति। अतः आश्रित क्रमरूपत्वात् पूर्वापरीभूता अवयवकत्वरूपा अवयवादि अवयवसः संपन्नात्मिका च या क्रिया, सा क्रिया सिद्धा वा असिद्धा वा सर्वापि क्रिया साध्यत्वेन अभिधीयते। यस्य अभिधानं साध्यत्वेन भवति सा एव क्रिया क्रियापदेन व्यपदिश्यते इति लक्षणं क्रियायाः व्यापारस्य। व्यापारस्य इदं लक्षणम् आगतम्। तत्र क्रियापदेन व्यवहारः इदानीं सिद्धः। तत्र प्रश्नम् उपस्थापयति ग्रन्थकारः। यदि सिद्धम् असिद्धं सर्वं क्रम अवयवसः क्रमेण उत्पत्स्यमानः सर्वोऽपि व्यापारः क्रियापदेन साध्यत्वेन अभिधीयमानः व्यापारः क्रियापदेन उच्यते, तदा एकः दोषः इदानीं दृश्यमानो विद्यते। दृग्गोचरी भवति एकः दोषः इति ग्रन्थकारस्य आशयः। ग्रन्थकारः कथयति पचति इत्यादौ भवद्भिरुच्यते। पचति इत्यत्र पाकव्यापारः साध्यत्वेन अभिधीयमानः पचति इत्यादौ। यद्यपि अत्र क्रिया असिद्धा वर्तते, पचति पक्षति इत्यादिषु सर्वेषु स्थलेषु क्रिया असिद्धा। अपाक्षीत अपचत पपाच इत्यादिषु स्थलेषु क्रिया सिद्धा। तर्हि पचति इत्यत्र पाकव्यापारः साध्यत्वेन अभिधीयमानः, किन्तु घञ् प्रत्यान्तः कृदन्तपदेन उपस्थाप्यः पाकशब्देन उपस्थाप्यः व्यापारः न साध्यत्वेन अभिधीयमानः। तत्र का वाचो युक्तिः? एकत्र पचति इत्यादौ साध्यत्वेन व्यापारः व्यापारस्य साध्यत्वेन प्रतीतिः अस्ति। पाकः इत्यादौ साध्यत्वेन प्रतीयमान व्यापारः नास्ति। तत्र का वाचो युक्तिः? किन्तु पाकः इत्यत्र साध्यत्वेनापि व्यापारः आगच्छति। यदि साध्यत्वेन व्यापारः पाक शब्देन नागच्छेत् तदा स्तोकं पाकः इति प्रयोगस्य सर्वथा असंगतिः स्यात्। अस्तोकादीनां कुत्र अन्वयः स्यात्? अतः तत्र
पाकः इत्यत्र साध्यत्वेन अभिधीयमानः यः व्यापारः विक्लित्यनुकूल व्यापारः स गुणीभूतः। गुणीभूते व्यापार जन्य विक्लितौ अस्तोकादीनाम् अभेदेन कर्मत्व विवक्षायां सत्याम् अस्तोकं पाकः इत्यपि वाक्यम् इदानीं व्यवहार पथि आगच्छति। किन्तु भवतां मनसि अवश्यम् आशंका भविष्यति। भवतां मनसि आशंका भविष्यति कथं, यदि पाकः इत्यत्र क्रियाद्वयी प्रतीयमाना पच धातुना साध्यत्वेन व्यापारः प्रतीयते विक्लित्यनुकूल व्यापारः, घय शब्देनापि घय प्रत्ययेनापि व्यापारः प्रतीयमानः। घय शब्देन भावे घई, भावे सिद्धावस्थापन्ने भावे अयं घय प्रत्ययः आगच्छति, तर्हि सिद्ध व्यापारः घय शब्देन आगच्छति, सोपि व्यापारः विक्लित्यम् उत्पादयति। किन्तु पच धातुना उत्पादयति, पच धातुना आगच्छति, साध्यत्व रूपः साध्यत्वेन अभिधीयमानः विक्लित्यनुकूल व्यापारः। तर्हि अनयोः प्रकृति प्रत्यार्थयोर्मध्ये कथम अन्वयः एतस्य विषये चर्चा बहुकालात् कास्यां चर्चा इदा क्रियमाणा वर्तते। अद्यापि क्रियते विद्वद्भिः, किन्तु तादृशाः विद्वांसः इदानीं नैव सन्ति कास्यामपि। कारणं न हि कोऽपि पाठयितुम् इच्छति, न हि कोऽपि पारंपरिक ग्रंथम अभ्यसितुम् इच्छति। अतएव कारणं विद्यायाः ह्रासः, पारंपरिक शास्त्राणां ह्रासः। यतोहि यदा यावत् पर्यन्तं परंपरायां न योगक्षामः तावत् पर्यन्तं शास्त्र विषये अस्माकं प्रवेशः सम्यक्तया भवितुं नार्हति। तत्र अस्माकं मित्राणि इदानीं माम् अवलोकयन्ति। पंडितप्रवराः राजस्थाने विराजमानाः राजधरमिश्र महाभागा, जैः साकम् अहं कार्यं कृतवान् जयपुरे। अल्पीयसा कालेन महान् आनन्दः अस्माभिः तत्र अधिगतः। तेषाम् अत्यन्तं समीचीनः स्वभावः। एतत् स्वाभाविकः महान् पंडितः मिश्र महाभागाः इदानीं सन्ति अत्र अन्तर्जाले। अतः अहं काश्याम् इदानीमपि आनन्दम् अनुभवामि यत् एवं भूताः अस्माकं मित्राणि तत्र विराजन्ते, कार्यं कुर्वन्ति। अनुदिनं पश्यामि, प्रौढमनोरमां पश्यामि। महान् आनन्दं महान्तम् आनन्दम् अहम् अनुभवामि। कारणं तैः साकं यादृशं सारल्यं मया अधिगतं न केनापि अन्येन विदुषा साकं। ते अत्यन्तं सरलाः सन्ति। ते मां पश्यन्ति, अहं कथयामि। काश्याम् एतादृशी चर्चा प्राचीन कालतः अस्ति आसीत् च। पाकः इत्यत्र कथम् अन्वयः। एकदा पुरी नगरे अहं गतवान् आसम्। तत्र वसंत भट्ट महाभागाः अध्यक्षाः सभायाम् आसन्। किशोर पाड़ी महाभागा, होता महाभागा, अनेके विद्वांसा नैके विद्वांसा तत्र विराजमानाः आसन्। तेषां सविधावपि इयं चर्चा तत्र जाता, कथम् अन्वयः। गुरुचरणानां समीपेपि चर्चा मया कृता। तदा गुरुचरणैरुक्तं स्ववृत्तिक्रियात्वत्व संसर्गेण प्रकृत्यर्थस्य प्रत्यार्थे अन्वयः इति प्रभाकाराः वदन्ति। प्रभाटीकाकाराः पंचोली महाभागा कथयन्ति पाकः इत्यत्र धातुपस्थाप्या क्रिया अवश्यं स्वीकर्तव्या। यदि धातुपस्थाप्या क्रिया गुणीभूता या वर्तते विक्लित्यनुकूल व्यापारः यदि नैव अभ्युपेते तदा अस्तोकादीनां विक्लित्तौ अन्वयः न स्यात्, येन स्तोकं पाकः इति वाक्यं न सिद्धेत्। किन्तु अन्वयः प्रत्यार्थे व्यापारे कथं, तदा पंचोलिनः वदन्ति स्ववृत्ति क्रियात्वत्व संसर्गेण प्रकृत्यर्थस्य
पच धात्वर्थस्य घयर्थे घयर्थे व्यापारे अन्वयः स्ववृत्ति क्रियात्वत्व संसर्गेण इति पंचोलिनः वदन्ति। एतादृशः व्यवहारः गुरुचरणानां सन्निधे अभूत्। तत्र मया उक्तम् अध्ययनावसरे यत् पंचोली महाभागाः यद् वदन्ति किं समीचीनम्, तदा गुरुचरणैः उक्तम् अयं संसर्गः बादरायणः, यथा अयमपि मनुष्यः अयमपि मनुष्यः, अस्य मनुष्यस्य अनेन मनुष्येण साकं स्ववृत्ति मनुष्यत्वत्व संसर्गेण अन्वयः, सर्वेषां पदार्थानां सर्वत्रापि अन्वयः कर्तुम् अनेन संसर्गेण जेन संसर्गेण शक्यते स संसर्गः बादरायणः न सर्वथा अभ्युपेयः। अतः पंचोलिनः यत् किमपि वदन्ति तत् न युक्तमिति गुरुचरणैरुक्तम् आसीत्। तस्मात् स्ववृत्ति क्रियात्वत्व संसर्गः अगतिक गतिकः संसर्गः, यदि अन्यः कश्चित् उपायः नो चेत् तदा संसर्गः बादरायणः संसर्गः गृह्यताम् इति गुरुचरणानां तात्पर्यमासीत्। किन्तु अस्माभिः विचार्यम्। तदनन्तरम् अहं यदा सन्यासी संस्कृत महाविद्यालये प्यासं राजराजेश्वरी मंदिर प्रांगणे भारतीचरणाः महान्तः तपस्विनः सदाचारिणः सन्ति। तैः साकम् एकदा चर्चा जाता, सम्मेलनं तत्र भूत्। तैरुक्तमासीत् कश्चन प्रश्नः विद्वद्भिः उपस्थाप्यः, तेषाम् आदेशानुसारम् अयमेव प्रश्नः मया तेषां प्रकोष्ठे, ते तपस्विनः इदानीमपि सन्ति, महान्तः सन्ति ललिताघट्टे, तस्मिन् काले मया प्रश्नः अयमेव उपस्थापितः, पाकः इत्यत्र प्रकृत्यर्थस्य प्रत्यार्थेन साकं कथम् अन्वयः। तैः विचिन्त्य उक्तं किञ्चित् क्षणानन्तरं यथा शीघ्रं भारतीचरणैः उक्तं जन्यत्व संसर्गेण अन्वयः, विक्लित्यनुकूल व्यापारजन्यः घयर्थ व्यापारः इति तेषाम् अभिप्रायः। तस्मिन् काले अहं नोक्तवान् किमपि तस्यां सभायां। सायंकाले गुरुचरणैः साकं गृहे आगतवान् अहं। तदा मया पृष्टं किं जन्यत्व संबंधेन अन्वयः पारंपरिकः स्वाभाविकः समीचीनः अस्ति न वा। तैरुक्तं ते भवन्ति तपस्विनः, यत्किमपि तैरुक्तं तदपि समीचीनं, किन्तु परंपरायां किमपि भिन्नं वर्तते। परंपरायां किमस्ति तस्मिन् काले गुरुचरणैरुक्तं यत् प्रकृत्या पच धातुना विक्लित्यनुकूल व्यापारः यः आगच्छति तत्र साध्यत्वं विशेषणतया भासते, साध्यत्व विशिष्टः व्यापारः विक्लित्यनुकूलः। किन्तु भावे घञ् सूत्रेण समागतः यः घञ् प्रत्ययः तेन यः व्यापारः आगच्छति सः सिद्धत्वोपलक्षित व्यापारः। तत्र सिद्धत्वम् उपलक्षणतया भासते, प्रकृत्यर्थे व्यापारे साध्यत्वं प्रकारतया भासते, किन्तु उपलक्षणं सर्वथा विद्यमानं न भवति। अतः विक्लित्यनुकूल साध्यत्व विशिष्ट व्यापारः विशेष व्यापारः, सिद्धत्वोपलक्षितः घञ् धातु उपस्थाप्य व्यापारः सामान्य व्यापारः, सामान्य विशेषयोर अभेदान्वयः इति रीत्या गुरुचरणैः प्रकृत्यर्थस्य प्रत्यार्थेन साकम् अन्वयः साधितः। मया उक्तं साध्यत्वं विशेषणतया भासते प्रकृत्यर्थ व्यापारे का वाचो युक्तिः। तदानीं काले तैरेव उक्तमासीत् यत् यावत् सिद्धमसिद्धं वा साध्यत्वेन विधीयते इति भर्तृहरि न उक्तं यद् वाक्यं तदेव प्रमाणम्। साध्यत्वेन विधीयमाना क्रिया विशेषणे तृतीया इति टीकाकाराणां मूलकाराणां तावद् यद् वचनं तत् प्रमाणम्। अतः सिद्धत्वं तावदुपलक्षणतया भासते, साध्यत्वं प्रकारतया भासते, अन्वये उपलक्षणं सर्वथा अविद्यमानं सद्व्यावर्तकं भवति। अतः सामान्य विशेषयोः सत्त्वे अभेदान्वयः प्रकृति प्रत्यार्थयोर् मध्ये न काचित् क्षतिः इति गुरुचरणानां पारंपरिक अभिप्रायः आसीत्।
एतादृशी चर्चा भूषणसारे बहुषु स्थलेषु विद्यते। अग्रे अहं करिष्यामि। अहम् अत्र अद्यैव विरमामि। विशेषतः अस्माकं नैके बान्धवाः शुभचिन्तकाः अत्र सन्नद्धाः सन्ति। तेभ्यः सर्वेभ्यः आचार्येभ्यः विद्वद्भ्यः अहं धन्यवादं प्रयच्छामि। वारंवारं भगवन्तं विश्वनाथं च वारंवारं प्रणम्य सर्वान् विदुषः स्मारं स्मारं आनंदं च अनुभूय अहम् अत्रैव विरमामि। सर्वेभ्यः पौनः पुण्यं धन्यवादं पुनः पुनः धन्यवादं च प्रयच्छामि। अत्रैव विरमामि। धन्यवादाः।